श्रीगुरुभ्यो नमः हरिः ॐ अत श्री श्रीप्रह्लादराजकृता श्रीनृसिंहस्तुतिः नारदा उवाच एवं सुरादय सर्वे ब्रह्मरुद्रःपुरःसराः नोपैतुम् अशकन्मन्यु सम्भ्रम्भं सुदुरासदं साक्षात् श्रीः प्रेषिता देवैः दृष्टात्तन्महदद्भुतम् अदृष्टाश्रुतपूर्वस्थानोपेयाय शंकिता प्रह्लादं प्रेशयामासा ब्रह्मा अवस्थितमंतिके तात प्रशमयोपि हि सुपित्रे कुवितं प्रभुं तथेति शनकैः राजन् महाभागवतो अर्भकः उपेत्य भुविकायेन ननाम विद्रुतांजलिः स्वदमूले पति तमर्भक विलोक्य दृपया परप्लु उत्ताप्यतः शीर्षण्यदतात्कंभुज कालात्रिया भयम सतत्कस्पर्शधुता किल शुभ सप्यक्तरात्दर्शन तत्दपद्मं तो हृद निवृत हृष्य नुक्लिन्नृदश्रुलोचन अस्त मनसा सुसमाहितः प्रेम गद्गदया वाचा हृदये क्षण प्रहलाउवाच ब्रह्मादय सुरगणा मुनयोत सिनमत वच सां प्रवाहै नाराधनम पुरगणरधुना पूर्णा किम तोष्ट उमार खाती समेह हरीरुग्रते जा वन्य धना विजनरूपा तपस्त्रुताऊजा स्तेज बुद्धि योगा है नाराधना यही भवंति ही परस्य पुम्सो भक्त्यातु तोष्ट भगवान् गजयुथा पाया विप्राद श्वशं वरिष्ठं मन्ये तदर्पितमनोवचने हितार्ता प्राणः सकुलं स तु भूरिमानः प्रभुरयं निजलाभपूर्णो मानं जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तत्त्वात्मने प्रतिमुखस्य यथा मुखश्रीः तस्मादहं विगत विक्लप ईश्वरस्य सर्वात्मनामपि गृणामि यथा मनीषं नीचोजया गुण विसर्गमनु प्रविष्टः पूयेत येन हि पुमान अनुवर्णितेन सर्वे हेमी विदिकरास्तव ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः तद्यच्छ मन्युमसरच्च हतस्त्वयाद्या मोदेतसाधुरपि urchika सर्पहत्या लोकाच्छ निवृत्तिमिताः प्रतियान्तु सर्वे रूपं नरसिंहविभवाययनां स्मरन्ति नाहं विभेमेजितते तेति भयानकास्य जिह्वाकने भ्रृकुटीर वसोग्रधम स्ात्रस्रजह क्षजकेशकुकर्ण निह्रादीत भादरी भिन्नकाग्रस्त्रोस्म्य हम कृपणवस्तलुस्सहग्र संसारचक्रकदना घ्रसताणीता भद्रस्वर्मीष्तमते घ्रिमूल प्रीतोपर्गशरण भयसे कदा यस्मात् प्रिया प्रियवियोग संयोग जन्म शोकाग्निना सकल योनि शुदस्य तदपि दुःख मतद्याहं भूमन भ्रमामि दिशमे तवदस्य योगं सोहं प्रियस्य सुहृदः परदेवताया लीला कथास्तव नरसिंह विरंचकीताह अञ्जस्तिदमन्य गुणविप्रयुक्तो दुर्गाणिते ते पादयुगालय हंससङ्गः बालस्य नेहशरणं पितरो नृसिंह नार्तस्य चागदमुदन्वति मञ्जतोऽनः तप्तस्य तत्प्रति विधिर्यह्याञ्जसेष्टस्तावत्प्रभो तनुभृतां तदुपेक्षितानाम् यस्मिन् यतो यर्ष्येन च यस्य यस्मात् अस्मै यथा अयमुत यस्त्वपरपरो वः भावः करोति विकरोति पृथक्स्वभावा संजोतितस्तथ किलं भवतः स्वरूपम् मायामनुस्वजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः चन्दोमयं यदजार्पितषोडशारं संसारचक्रमचकोतितरे त्वदन्यः सत्वि नि विजितात्मगुणस्त काशी विसृज्य विसर्गशक्ति चक्रे विस्पृठमजरषोडशारे निष्पीड्यनमकर्ष विभो प्रपन्नम दृष्ट्वा मादिभ किलिष्टानयुश्रिभ्यो मा वैच्यतिजनोम ये हास कुस विजृंतभ्रू विस्फूर्जितेन लुलिताः स तु ते निरस्तः तस्मादमुस्तनुभृता महिमाशिशोऽज्ञ आयुश्रियं विभोमैन्द्रियमविरिञ्चात् नेच्छामि ते विलुलितानु उरुविक्रमेण कालात्मनोपनय मां निजभृत्यपार्श्वम् कुत्राशिषस्तुतिसुखामृगतृष्णरूपाः क्वेदं कले परमशेषरुजां विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवैशमयन्दुरापैः क्वाहं रजप्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवश्च न वैरमया यन्मेऽर्पितशिरसि पद्मकरप्रसादः नैषा परावरमतिर्भवतो ननु स्यात् जन्तो यथात्मसुहृदो जगस्ततापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रववाहि कूपे कामाभिकाम मनुयः प्रपतन्प्रसङ्गात् कृत्वात्मसासुरर्षिणभगवन्गृहीत सोऽहं कतनुविसृजे तव भृत्यसेवाम् मत्प्राणरक्षणमनन्तपितुर्बुधं च मन्ये स्वभृत्यऋषिवाक्यमृतं विधातुं खड्गं प्रगृह्य यदवोचद असद्विधिस्तु स्वामीश्वरो मदपरोवतुकं हरामि एकस्त्वमेव जगते तदमुशयत्वा माद्यन्तयोः पृथगव्यस्यसि मध्यतच्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो मायायदात्मपरबुद्धिरियं ह्यपार्ता यद्यस्य जन्मनिधनं स्थितिरीक्षणं च तद्वैतदेव वसुकालवदुष्टितर्वोः येनमात्मनि जगद्विलयाम्भुमध्ये शेषे स्वतो निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिवीतनिद्रः स्तुर्येस्ततो न तु तमो न गुणाञ्च युग्मे तस्यैव ते वपुरिदं निजकालशक्त्या संजोतितप्रकृतिधर्मिण आत्मगूढम् अम्बस्य नन्तशेनाद्विरमस्तमाधेर्नाभेरभूस्त्वकणिकाद्वटवन्महाब्जम् तत्संभवः कविरतोऽन्यदपश्यमानास्त्वाम्बीजमात्मनि ततं स्वबर्हि विचिन्त्या नाविन्ददब्दशतमस्तु निमज्जमानो जातेऽङ्कुरेकतमहोमुपलभेतबीजम् सत्त्वात्मयोनिरतिविस्मित आश्रितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावः त्वामात्मनीशभुवि गन्धमिवातिसूक्ष्मं भूतेन्द्रियाशमयं विततं ददर्शा एवं सहस्रवदनाङ्गै शिरःकरोरुर्नासास्य कर्णनयनाभरणयुधाढ्यं मायामयं सदुपलक्ष्मी तसन्नवेशं दृष्ट्वा महापौरुषमाप मुदं विरिञ्चः तस्मै भवान्वयशिरस्तनुतां च बिभ्रद्वेद्रुहावतिबलौ मधुकैटभाक्यौ हत्वानयच्युतिगणांस्तु रजस्तमस्ता सत्वं तव प्रियतमां तनुमा मनन्ति इत्थं ऋतिर्यगृहिदेवजावतारैः लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मं महापूरुषपाशियुगानुवृत्तं छन्नः कलौ यदभव त्रियुगोऽसि तत्त्वम् नैतन्मनस्तव कथासु विकुण्ठनाथा संप्रीयते दुरितदुष्टमसाधुतीव्रम् कामातुरम् हर्षशोकभयेषणार्थं तस्मिन् कथं तव प्रमुषामि लीनः जिह्वैकतोच्युतविकर्षति मा वितृप्ता शिश्णोऽन्यतस्तगुदरं श्रवणं कुतच्चित् घ्राणोऽन्यतश्च फलधृक् च कर्मशक्तिर्बर्ह्यस्य पत्न्या इव गेहपतिं लुनन्ती एवं स्वकर्मपतितं भववैतरण्या मनोऽन्यजन्ममरणाशनभीतभीतम् पश्यंजनम स्वर विग्रहवैरम हमति पारचर पिप्रुहिमूढ़ मध्या कोन्वत्ते किल गुरो भगवं प्रयास उत्ता लोपहेतो मूढ़ु वै महादनुग्रह आत्मबंधो किं तेन ते प्रियजनासेता नोद्विजे परमे भवैतरण्य सदिरिय गाय न महा अमृत मग्न चित्तः ततो विमुक चेतस इन्द्रियार्था माया सुखाय भरमुद्वहतो यु मूढान् प्राएण देव मुनयस्त विमुक्ति कामा मौनम चरन्ति विजने परमार्थ निष्ठाः नयनां विहाय कृपणां विमुक्शु एको नान्यं तदन््य शरणं भमतोनुपश्ये यमैथुनागृहधम हि तुच्चम कंडूयेन कर दुख दुक्क दुख तृप्यती नेह कृपुख भाज कंडूतिवन्मनसीज विषहेत धीर मौनौव्रतश्रुततपोधन स्वधर्मा व्याख्याहो जप सधयापवर्ग्यापरम पुषते झितेद्रििया वार्ता भवन्त्युतनवात्र तु धाम्बिकानाम् रूपे इमे सदसदि तव वेददृष्टे बीज्वाङ्कुराविव न चान्यदरूपकस्य युक्तासमक्षमुभयत्र विचक्षते त्वां योगेन वह्निमिव दारुषो नान्यतः स्यात् त्वं वायुरग्निरवनिर्वियधम्बुयात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहच्च सर्वं त्वमेव सगुणो विगुणच्च भूमन् अन्यस्त्वदस्यपि मनोवचनानिरुक्तम् नैते गुणानुगुणिनो महदादयो ये सर्वे मनःप्रभुतयः सह देवमर्त्या अद्यन्तवन्तमुरुगाय विदन्ति हि त्वाम् एवं विरमन्ति शब्दात् तत्ते पूजाः कर्मस्मृतिचरणयोः श्रवणं कथायां संसेवया त्वयि विनेति षडङ्गया किं भक्तिं जनपरमहंसगतौ लभेता नारदा उवाच एताद्वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतोयतमन्युरभाषता श्री भगवान उवाच प्रहलादः भद्रम् भद्रम् ते प्रीतो हम ते आसुरोत्तमः वरम् उर्निश्वाभिमतं कामपुरोस्मे हम्रुणाम् माम् प्रीन्ता आश्मन् दर्शनं दुर्लभं हीमे दृष्टवाम् माम् न पुनर्जन्तु रात्मानाम् तप्तो मर्हति धीरा सर्वभावेन। साधवः शयस्कामा महाभागा सर्वासामांशिशांपतिम् श्री नारदः उवाच एवम् प्रलोभ्यमानोपि वरैर लोक प्रलोभनैः एकांतिताद् भगवतिनै च तान सुरोत्तमः इति प्रह्लादकृतसे नरसिम्हा